रम्यं रुचिरं नवं नवं तदेव सस्वन् मनसो महोत्सवं तदेव शोकार्णवशोषणं नृणाम्यं तम श्लोक यशोऽनुगीयते पुरा मया प्रोक्तमजायनाभिः परमे निशरणाय ममाधिशर्ये ज्ञानं परमन्महिमा ववासं यत्सुरयो भागवतं वदन्ति ॐ सच्चिदानन्दरूपाय विश्वोत्पत्त्यधिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः यं प्रभजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरा जुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि हे राधे वृषभानुभूपतनये हे पूर्णचंद्रानने हे कांते कमनीय कोकिलरवे वृंदावनाधीश्वरी हे मत्प्राणपरायणे चरशिखे हे सर्वयूथेश्वरी आगत्य त्वरितं प्रतप्त मनसं मां दीनमानन्दय हे राधे वृषभानुभूपतनये सर्वेश्वरी राधिके हे कृष्णन पंकजभ्रमरिके कृष्णप्रिये माधवी हे वृंदावन नागरी गुणगुरो दामोदर प्रेयसी हे श्रीललितादिक प्रिय सखी प्राणाधिपे पाहि मां अथ श्रीमद्भागवत महापुराण नवमस्कन्ध अथ विंशोऽध्यायः श्रीशुक उवाच पुरर्वंशं प्रवक्ष्यामि यत्र जातोऽसि भारत यत्र राजर्षयो वंश्य ब्रह्म वंश्यास्त जगिरे जन्मे जयो ह्यभूत् पुरो प्रचिन्वांस्तत्सुतस्ततः प्रविरोध नम शूर्वै तस्माच्चारुपदो भवद् तस्य सुदुरभूत् पुत्रस्तस्मात् बहुगवस्ततः संयातिस्तस्याहं याति रौद्राश्वस्तत्सुतस्मृतः मृतेयुस्तस्य कुक्षेयुः स्थण्डिलेयुः कृतेयुगः जलेयुः सन्ततेयुश्च धर्मसत्यव्रतेयवः दशैते सरसः पुत्रा वनेयुश्चावम स्मृतः घृता चामिन्द्रियाणीव मुख्यस्य जगदात्मनः ऋतेयोरन्तिभारोऽभूत् त्रयस्तस्यात्मजा नृप सुमतिर्ध्रुवो प्रतिरथः कण्डो प्रतिरथात्मजः तस्य मेधाः तिथिस्तस्मात् प्रष्कण्वाद्याद्विजातयः पुत्रोऽभूत् सुमतेरेभ्यो दुष्यन्तस्तत्सुतो मतः दुष्यन्तो मृगयां यातः कर्णाश्रमपरं गतः तत्राशीनां स्वप्रभया मण्डयन्ति भ्रमामिव विलोक्य सद्यो मुहे देवमायामिव स्त्रियं बभाषे ताम्बरारोहां भटहि कपि कतिपयैर्वृतः तद्दर्शनप्रमुदितः संनिवृत्तपरिश्रमः पप्रच्छ कामसन्तप्तः ब्रह्म प्रहसन् श्लश्मया गिरा कातुं कमलपत्राक्षि कस्यासि हृदयङ्गमे किम्बा चिकीर्षितं त्वत्र भवत्या निर्जने वनेत्य व्यक्तं राजन्यतनयां वेद्म्यहं त्वां सुमध्यमे न हि चेतः पौरवाण मधर्मे हे रमते क्वचिद् शकुन्तलोवाच विश्वामित्रात्मजैवाहं त्यक्ता मे न कया वने वेदैतद् भगवान् कर्णो वीर किं करवामते आशितां हरविहरबिन्दाक्ष गृहतामरणं च नः भुजतां सन्ति निवारा उषतां यदि रोचते दुष्यन्त उवाच उपपन्नमिदं शुभ्रु जातायाः कुशिकान्वये स्वयं हि वृणते राज्ञं कन्यकः सदृशं वरम् ओमित्युक्ते यथा धर्म उपयमे शकुन्तलां गन्धर्वविधिना राजा देशकालविधानवित् अमोघवीर्यो राजर्षिर्महिष्यां वीर्यमा दधे स्वभूते स्वपुरं यातः कालेनाश्रुतसाश्रुतं कर्णः कुमारस्य वने चक्रे समुचिताः क्रियाः बद्ध्वा मृगेन्द्रांस्तरसा क्रीडति स्म सबालकः तं दुर ते विक्रांत मादाय प्रमदोत्तमा हरे रमसाम ससंभूतं भर्तुरन्तिकमागमत् यदा न जगृहे राजा भार्यापुत्रावनिन्दितौ शृणुतां श्रभूतानां खे बागाः शरीरिणे माता भस्त्रा पितुः पुत्रो येन जातः स एव सः भरस्वपुत्रं दुष्यन्त मांस्थाः शकुन्तलां रेतोधः पुत्रो नयति नरदेव यमक्षयात् त्वं चास्य धाता गर्भस्य सत्यमाः शकुन्तला पितरि उपरतेष्वपि चक्रवर्ती महायशः महिमा गीयते तस्य हरे रंश भुवो भुवि चक्रं दक्षिणः हस्तेस्य पद्मकोशस्य पादयः इजे महाभिषेकेण स्वभिषिक्तो धीराड्विभुः पञ्चपञ्चाशतामेधे गङ्गायां मनुवाजिभिः मां तेयं पुरोधाय यमुनाया मनु प्रभोः अष्टसप्ततिमेध्यास्वां बबन्ध प्रदद वसु भरतस्य हि दौष्यन्ति रग्निः साचीः गुणे चितः सहस्रं वद्वशो यस्मिन् ब्राह्मणा वा बिभेजिरे त्रयास्त्रिंशतं ह्यस्वान् बद्ध्वा विस्मापयन निर्पान् दौष्यन्तरित्यमगान् मायां देवानां गुरुमायौ मृगान् शुक्लदत्तः कृष्णन् हिरण्येन पतिपरिहृतान् अदात् कर्मणि मोष्णारे
नियुतानि चतुर्दश भरतस्य महत्कर्म न पूर्वे न परे नृपः नैवा पूर्णैव प्राप्स्यन्ति बाहुभ्यां त्रिदिवं यथा किरातहूणान् यवनान् किरातहूणान् यवना नन्द्रान् कङ्कान् खसान् छगान् अब्रह्मण्यान् नृपांसाहन् म्लेच्छान् दिग्विजयखिलान् जित्वा पुरासुरा देवान् ये रसौकांसि भेजिरे देवस्त्रियो रसान्वितः प्राणिभिः पुनराहरत् सर्वकामान् दुदुहतुः प्रजानां तस्य रोदसे समास्त्रीणवसाहस्रीर्दिक्षु चक्रमवर्तयत् ससम्राट् लोकपालाख्य मैश्वर्यमभि मधिराट् श्रियम् चक्रम चास्खलित प्राण मृषेपरा तस्पैदर्भ्य पत्न्यस्तिस्र सुसम्मता जघ्नुस्त्याग भयात्त्रन नानुबा इति रीते तस्वीतथे वंशी तदर्थम यदत सुत मरुत मरुतस्तोमेन मरुतो भरद्वाज मुद अंतर्वत्न्या भ्रातृपत्न्या मैथुनाय बृहस्पति प्रवृत्त बाधि गर्भम सप्वा वीर्यम वासृजत तम त्यक्तु काम ममता भर्तृत्याग विशंकिता नाम निर्वचनम तस्य श्लोकमेनम सुराजवो मूढ़े भरद्वाजमिमं भरद्वाजं बृहस्पते यातो यदुक्त्वा पितरौ भरद्वाजस्ततस्त्वयं चोद्यमाना शुरैरेवं मत्वा वितथमात्मजं व्यश्रीजन् मरुतो बिभ्रन् दत्त्वयं वितथे नये इति श्रीमद्भागवत महाप्राणिपारमहंसं संहितायां नवमस्कन्धे विंशोऽध्यायः श्रीहरये नमः भक्तिसुतोत्तरणो गृहीत्वा प्रेमैकरूपा सहसा विराजित श्रीकृष्ण गोविंद हरे मुरारे नाथेति नाम निमहुर्वदन्ति अथ एकविंशोऽध्यायः श्रीशुक उवाच वितथस्य सुतो मन बृहत्क्षत्रो जयस्ततः महावीर्यो नरो गर्गः संकृतिस्तु नरात्मजः गुरुश्च रन्तिदेवस्य संकृतेः पाण्डुनन्दन रन्तिदेवस्य हि यश इहा मूत्र च गीयते बियादवितस्य वदद्दतो लब्धं लब्धं बुभुक्षतः निष्किञ्चनस्य स्थिरस्य सकुटुम्बस्य सीदतः व्यतियुरश्च चत्वारिं सदहान्य व्यतियुरष्टचत्वारिं सदहान्यपिबतः किल व्यतियुरष्टचत्वारिं स दहान्यपिबतः किल घृतपायसं यावं त्वयं प्रातरुपस्थितं कृष्णप्रातकुटुम्बस्य क्षुत्रिभ्यां जातवेपथोः अतिथिर्ब्राह्मणः काले भोक्तु कामस्य चागमत् तस्मै संव्यभजत् स्वर्ण मादृत्य सदयान्तः हरिं सर्वत्र सम्पश्यन् स भुक्त्वा प्रयद्विजः अथान्यो भोक्ष्यमाणस्य विभक्तस्य महीपते विभक्तं व्यभजत तस्मै विशलाय हरिं स्मरन् याते शूद्रे तमण्योगा दतिथिः स्वभिरावृतः राजन् मेहदीयतामन्दं सगणाय बुभुक्षते स आदृत्यावशिष्टं यद् बहुमानपुरस्कृतं तच्च दत्त्वा नमस्कृते स्वभ्य स्वपतये विभो पानीयमात्रमुचेशं तच्चैकपरितर्पणं पाश्यतः पुतुल्कशोभ्यागा द्वपोद्येह्य शुभस्य मे तस्य तां करुणां वाचं निशम्य विपुलश्रमं कृपया भृशसन्तप्त इदमहामृतं वचः न कामयेहं गतिमीश्वरान् परा मष्टर्भियुक्ताम पुनर्भवं वा आर्तिं प्रपद्येखिल देहभाजा मन्तस्थितो येन भवन्त्यः दुःखाः क्षुत्रिश्रमो गात्र परिश्रमश्च दैन्यं क्रमः शोक विषादमोह सर्वे निवृत्तः कृपणस्य जन्तो जिजीविशोर्जीव जलार्पणान्वे इति प्रभाष्य पानीयं म्रियमाणः पिपाशया पुल्कषाया ददाधीरो निसर्गकर्णो नृपः तस्य त्रिभुवनाधीशः फलदः फलमिच्छताम् आत्मानं दर्शयाञ्चक्रुर् माया विष्णु विनिर्मितः सवै तेभ्यो नमस्कृत्य निस्सङ्गो विगतस्पृह वासुदेवे भगवति भक्त्या चक्रे मनः परम् ईश्वरालम्बनं चित्तं कुर्वतो नन्यराधसः माया गुणमयी राजं स्वप्नवत् प्रत्यलीयत तत्प्रसङ्गानुभावेन रन्तिदेवानुवर्तिनः अभवन् योगिनः सर्वे नारायणपरायणः गर्गाच्छिन्निस्ततो गार्ग्यः क्षेत्रात् ब्रह्म ह्यवर्तत दुरितक्षयो महावीर्यात् तस्य त्रयारुणिः कविः पुष्करारुणिरित्यत्र ये ब्राह्मणगतिं गतः बृहत्क्षेत्रस्य पुत्रोऽभूत् हस्ति तद्धस्तिनः पुरम् अजमीढो द्विमीढश्च पुरुमीढश्च हस्तिनः अजमीढस्य वंश्यः इष्युः प्रियमेधादयो द्विजः अजमीढाद् बृहदिषुस्तस्य पुत्रो बृहद् धनुः
बृहत्कायस्तनास्तस्य पुत्र आसीत् जयद्रथः तत्सुतो विशदास्तस्य सेनजित समजायत रुचिराश्वो दृढहनुः काश्यो वत्सश्च तत्सुतः रुचिराश्वसुतः पार पृथुसेनस्तदात्मजः पारस्य तनयो नीपस्तस्य पुत्रशतं त्वभूत् सकृतव्यां सुखकन्याय ब्रह्मदत्तमजी जनद सयोगी गवी भार्यायां विश्वक्षेन मधात् सुतं जैगी सव्योपदेशेन योगतन्त्रं चकारः उदक्ष्वनास्ततस्तस्मात् भल्लादो बार्हदी सवाः यवि नरो द्विमीढस्य कृतिमां तत्सुतः स्मितः नाम्ना सत्यधृतिर्यस्य दृढनेमिः सुपार्श्वकृत सुपार्श्वात् सुमतिस्तस्य पुत्रः सन्ततिमां ततः कृतिर्हिरण्यनाभार्यो योगं प्राप्य जगौ स्म षट् समितः प्राचिसां वै नीपो युग्रायुधस्ततः तस्य क्षेम्यः सुवीरोऽथ सुवीरस्य रिपुञ्जयः ततो बहुरथो नाम पुरुमीढो प्रजोः भवत् नलिन्यामजमीढस्य नीलः शान्तिः सुतस्ततः शान्तिः सुशान्तिस्तत्पुत्रः पुरुजोर्कस्ततो भवद् भर्म्याश्वस्तनयस्तस्य पञ्चाशन्मुद्गलादयः यविनरो बृहदिशुः काम्पिल्यः सञ्जयः सुतः भर्म्याश्वः प्राहपुत्रा मे पञ्चानां रक्षणाय हि विषयाणामलमिमे इति पञ्चालसङ्गितः मुद्गलाद् ब्रह्मनिर्वृत्तं गोत्रं मौद्गल्यसङ्गितं मिथुनम् मुद्गलाद् भार्म्याद् दिवो दासः पुमानभूद् अहल्याकन्यकायस्यां सतानन्दस्तु गौतमात् तस्य सत्यधृतिः पुत्रो धनुर्वेद विशारदः सरद्वांस्तत्सुतो यस्मा दुर्वशी दर्शनात् किल सरस्तम्भे पतदरेतो मिथुनं तदभूच्छुहं तद्दृष्ट्वा कृपया गृणा छन्तनुर्मृगयां चरन् कृपा कुमारः कन्या च द्रोणपत्न्य भवत् कृपी इति श्रीमदात् महापुराणे पारमहंसं नमस्कन्दे एकविंशोऽध्याय श्रीहराय नमः भक्तिशुद्धौतरणगृहे तप्रेमैकरूपाशस विराशित् श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति गोविन्द गोविन्द हरे मुरारे गोविन्द गोविन्द मुकुन्द कृष्ण गोविन्द गोविन्द रथाङ्गपाणे गोविन्द दामोदर माधवेति अथ द्वाविंशोऽध्यायः श्रीशुक उवाच मित्रेयुश्च दिवो दासाच्यवनस्तात् सुतो नृप सुदासः स देवोऽथ सोमको जन्तु जन्मकृत तस्य पुत्रशतं तेषां यवीयान् त्रिशतः सुतः द्रुपदो द्रौपदी तस्य धृष्ट द्रुपदो द्रौपदीतस्य धृष्टद्युम्नादयः सुताः धृष्टद्युम्नात् धृष्टकेतुः भार्म्य पञ्चालका इमे योजमीढ सुतो ह्यन्य ऋक्षः संवरणस्ततः तपत्यां सूर्यकन्यायां कुरुक्षेत्रपतिः कुरोः परीक्षित सुधनुर्जन्नुर्निषद्वाश्वः कुरोः सुतः सुहोत्वो सुधनुषश्च्यवनोऽथ ततः कृति वसुस्तस्य परिचरो बृहद्रथ मुख्यास्ततः कुशाम्ब मत्स्य प्रत्यग्र चेदिपाद्यश्च चेदिपः बृहद्रथात् कुशाग्रो भू दृशवस्तस्य तत् सुतः उजे जज्ञे सत्यहितोपत्यं पुष्पवांस्तत्सुतो जहो अन्यस्यां चापि भार्यायां सकले द्वे बृहद्रथा ते मात्रा बहिरुदसृष्टे जरया चाभिसन्दिते जीव जीवेति क्रीडन्त्या जरासन्दो भवद सुतः ततश्च ततश्च सह देवोऽभूद् सोमापीर्यसुतश्रवः परीक्षीदनपत्योऽभूद् सुरथो नाम जाह्नवः ततो विदुरथस्तस्मात् सार्वभौमस्ततो भवद् जयसेनस्तत्तनयो राधिकोतो युतो ह्यभूत् ततश्च क्रोधनास्तस्मात् देवातिथिरमुष्य च ऋष्यस्तस्य दिलीपोऽभूत् प्रतिपस्तस्य चात्मजः देवापि सन्तनुस्तस्य बाल्यक इति चात्मजः पितृराज्यं परित्यज्य देवापि स्तुवनं गतः अभवच्छन्तनो राजा प्राङ्महाभिषसङ्गितः यमयं कराभ्यां स्पृशति जीर्णं यौवनमेति सः शान्तिमाप्नोति चैव आज्ञां कर्मणा तेन सन्तनोः समाद्वादशतद्राजे नववर्ष यदा विभोः सन्तनुर्ब्राह्मणैरुक्तः परिवेतायमग्रभोग राज्यं देह्यग्र जायासु पुरराष्ट्रविवृद्धये
एवं मुक्तो द्विजैर्ज्येष्ठं छन्दया माशसो ब्रवीद तन्मन्त्री प्रहितैर्विप्रैर्वेदाद् विभ्रंसितो गिरा वेद बाधाति बाधान्वै तदा देवो बवर्षः देवापिर्योगमास्थाय कलापग्राममाश्रितः सोमपुंसे कलौ नष्टे कृतादौ स्थापयिष्यति बालिकात् सोमदत्तोऽभूद् भूरिर्भूरिश्रवास्ततः सलश्च सन्तनोरासीद् गङ्गायां भीष्म आत्मवान् सर्वधर्मविदां श्रेष्ठो महाभागवतः कविः वीरयुथाग्रणीर्येण रामोऽपि युधिते तोषितः सन्तनोर्दासकन्यायां जज्ञे चित्राङ्गदः सुतः विचित्रवीर्यश्चावरजो नाम्ना चित्राङ्गदो हतः यस्यां पराशरात् साक्षात् दवतीर्णो हरेः कला वेदगुप्तो मुनिः कृष्णो यतोऽहमिदमध्यगां हित्वा स्वशिष्यान् पैलादिन् भगवान् बालरायणः महां पुत्राय शान्ताय परं गुह्यमिदं जगो विचित्रवीर्योऽथो वाह काशीराजसुते बलाद् स्वयंवरादुपानीते अम्बिकां बालिके उभे तयोरासक्तहृदयो गृहीतो यस्मणामृतः क्षेत्रे प्रदर्श्य वै भ्रातुर्मातृक्तो बालरायणः धृतराष्ट्रं च पाण्डुं च विदुरं चाप्यजी जनद गान्धार्यां धृतराष्ट्रस्य जज्ञपुत्रशतं निर्प तत्र दुर्योधनो ज्येष्ठो दुश्शला चापि कन्यका सापान्मैथुनारुद्धस्य पाण्डोः कुन्त्यां महारथः जाता धर्मानिलेन्द्रेभ्यो युधिष्ठिरमुखाश्रयः नकुलः सदेवस्य माद्र्यां न सत्यश्रयः द्रौपद्यां पञ्च पञ्चभ्यः पुत्रास्ति पितरो भवन् युधिष्ठिरात् प्रतिविन्ध्य सुतसेनो भृगोदरात् अर्जुनाश्रुतकीर्तिस्तु शतानेकस्तु नाकुलिः सहदेवसुतो राजन् श्रुतकर्मा तथा परे युधिष्ठिरादुपौरव्यां देवकोथ घटोत्कचः भीमसेनाधिडिम्बायां काल्यां सर्वगतस्ततः सहदेवासुहोत्रं तु विजयासुतपार्वती को करेणहं करेणुमत्यां नकुलो निरमित्रं च तथार्जुनः इरावन्तमुलुप्यां वै सुतायां बभ्रुवाहनं मणिपुरपतेषु अपि तत्पुत्रः पुत्रिका सुतः तव तातः सुभद्राय मोभिमन्युरजायत सर्वाहतीरथजिद वीर उत्तरायां ततो भवान् परीक्षणेषु कुरुषु द्रौणैर्ब्रह्मास्त्र तेजसा त्वं च कृष्णानुभावेन सजीवो मोचितोऽन्तकात् तवे मे तनयास्तात् जनमे जयपूर्वकः श्रुतसेनो भीमसेन उग्रसेनश्च वीर्यवान् जनमे जयस्त्वां विदित्वा तक्षकान् निधनं गतं सर्पान् वै सर्पगा सर्पान् वै सर्पयागाग्नौ सहोष्यति रुषान्वितः कावशेयं पुरोधाय तुरं तुरगमेः धयाट् समन्तात् पृथिवीं सर्वां जित्वा यक्षति चाध्वरेः तस्य पुत्रः सतानीको याज्ञवल्क्यात्रयं पठन् अस्त्रज्ञानं क्रियाज्ञानं शौनकात् परमेशति सहस्रानीकस्तत्पुत्र स्ततश्च इव स्वमेधयः असीमः कृष्णस्तस्यापि नेमिचक्रस्तु तत्सुतः गजा होये हे हृते नद्या कौशाम्ब्यां साधु वत्स्यति उक्तस्ततश्चित्ररथस्तस्मात् कविरथः सुतः तस्मात् च वृष्टिमांस्तस्य सुषेणोऽथ महीपतिः सुनीथस्तस्य भविता नृक्ष नृचक्षुर्यत् सुखी नलः परिप्लवः परिप्लवः सुतस्तस्मान् मेधावी सुनयात्मजः निरपञ्जयस्ततो दुर्वस्तिमिस्तस्माज्जनिष्यति तिमेर्बृहद्रथस्तस्मात् शतानीकः सुदासजः शतानीका दुर्दमनस्तस्यापत्यं बहिनरः दण्डपाणिर्निमिस्तस्य क्षेमको भविता नृपः ब्रह्मक्षेत्रस्य वै प्रोक्तो वंशोदेवर्षिषत्कृतः क्षेमकं प्राप्य राजानं संस्थां प्राप्स्यति वै कलौ अथमा गधराजानु भवितारो वदामि ते भविता सहदेवस्य मार्जारीर्यत्सुत श्रुतस्रवाः ततो युतायुतस्यापि निर्मित्रोऽथ तत्सुतः शुनक् सुनक्षत्रात् बृहत्सेनोऽथ कर्मजद् ततः श्रीतञ्जयाद्विप्रः शुचिस्तस्य भविष्यति क्षेमोऽथ सुव्रतस्तस्मात् धर्मसूत्रः समस्ततः द्युमत्सेनोऽथ सुमतिः शुबलो जनिता ततः सुनीथः सत्यजिदथ विश्वजिद् यदरिपुञ्जयः बारहद्रथाश्च भूपाला भाव्यः सहस्रवत्सरम् इति श्रीमद्वादिमा प्राणिपालं संस्कृतां नमस्कन्दिद्वारं सुदया श्रीहराय नमः भवतु भवतो तरुणो गृहीत्वा प्रेमे करुपा सहसा विरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथ।
अथ तिनामानिमुर्वदन्ति अथ त्रयोविंशोऽध्यायः श्रीसुभवाच अनुः सभा नरश्चक्षुः परोक्षश्च त्रयः सुताः सभा नरा कालनरः सृञ्जयस्तत्सुतस्ततः जनमेजयस्तस्य पुत्रो महाशीलो महामनः ऊषि नरस्थितिक्षुश्च महामनस आत्मजो शिविर्वनः समीर्दक्षश्च त्वारोषी नरात्मजः विषादर्भा सुवीरश्च मद्रः कैकेय आत्मजः शिवेस्तत्वार एव आसं स्थितिक्षोश्च रुषाद्रथः ततो हेमोऽथ सुतपा बलिः सुतपसोऽभवद् अङ्गभङ्गकलिङ्गाद्यः सुहुमपुण्ड्रान्ध्रसंहितः जगिरे दीर्घतमसो बलेः क्षेत्रे महेक्षितः चक्रुः स्वनाम्ना विषयान् षडिमान् प्राचकां प्राचकांस्तते खनपानोऽङ्गतो जगे तस्माद्दिविरथस्ततः सुतो धर्मरथो यस्य जगे चित्ररथो प्रजाः रोमपाद इति ख्यातः तस्मै दशरथः सखा शान्तां सुकन्यां प्रायश दृश्य श्रृङ्ग उवाहतां देवे वर्षति यं राम आनीन्युर्हरिणी सुतं नाट्यसङ्गीतबादित्रैर्विभ्रमालिङ्गनारहणैः शतुराज्ञोः नपत्यस्य निरुपेष्टिं मरुत्वतः प्रजा मदा दशरथो येन लेभे प्रजाः प्रजाः चतुरङ्गो रोमपादात् पृथुलाक्षस् तु तत्सुतः बृहद्रथो बृहद्कर्मा बृहद्भानुश्च तत्सुतः आद्याद् बृहन्मनास्तस्मात् जयद्रथ उदाहितः विजयस्तस्य सम्भूत्यां ततो धृतिरजायत ततो धृतपतस्तस्य सत्कर्मा धीरथस्ततः योऽसौः गङ्गातटे क्रीडन् मञ्जुषान्तर्गतं शिशुं कुन्त्यापबिद्धं कानीन मनपत्यो करोत् सुतं वृषसेनः सुतस्तस्य कर्णस्य जगति पतेः द्रुह्योश्च तनयो बभ्रु सेतुस्तस्यात्मजस्ततः आरब्धस्तस्य गान्धारस्तस्य धर्मस्ततो धृतः धृतस्य दुर्मनास्तस्मात् प्रचेतः प्राचेत संशतं म्लेच्छाधिपदयो भुवन् नुदीचिं दिशमाश्रितः तुर्वशोश्च सुतो बन्नेर्भर्वोऽथ भानुमान् त्रिभानुस्तत्सुतोऽस्म्यस्यापि करन्धम उदारभिः मरुतस्तत्सुतो पुत्रः पुत्रं पौरवमन्वभूत् दुष्यन्तः स पुनर्भेजे स्वंवंशं राज्यकामुकः याते ज्येष्ठपुत्रस्य यदुर्वंशं नरर्षभः वर्णयामि महापुण्यं सर्वपापहरं नृणां यदुर्वंशं नरः श्रुत्वा सर्वपाप हि प्रमुच्यते यत्रावतीर्णो भगवान् परमात्मा नराकृतिः यदोः सहस्रजी इति क्रोष्टा नलो रिपुरिति सुतः चत्वारः शूनवस्तत्र सतजित् प्रथमात्मजः माहयो वेणुहयो हयश्चेति तत्सुतः धर्मस्तु हयसुतो नेत्रः कुन्तेः पिता ततः सोहञ्जीरभवत् कुन्तेर्महिष्मान् भद्रसेनकः दुर्मदो भद्रसेनस्य धनकः कृतवीर्यशोः कृताग्निः कृतवर्मा च कृतौजा धनकात्मजः अधुना कृतवीर्यस्य सप्तद्वीपेश्वरो भवत् दत्तात्रेयाधरेरंश प्राप्तयोः महागुणः ननूनं कातवीर्यस्य गतिं यास्यन्ति पार्थिवाः यज्ञानतपोयोगश्रुतवीर्यजयादिभिः पञ्चाशीतिसहस्राणि हव्याहतबलः समः अनष्टवित्तस्मरणो बुभुजे क्षय षड्वशो तस्य पुत्रसहस्रेषु पञ्चैवोर्वरितामृधे जयध्वजा सुरसेनो वृषभो मधुरोर्जितः जयध्वजा तालजङ्घ तस्य पुत्रशतं त्वभोद् क्षत्रं यत् तालजङ्घाख्य मौर्वतेजोपसंहृतम् तेषां ज्येष्ठो वीतिहोत्रो वृष्णिः पुत्रो मधोः स्मितः तस्य पुत्रशतं त्वासीत् वृष्णिज्येष्ठं यतः कुलं माधवा वृष्णयो राजन् यादवाश्चेति संहितः यदुपुत्रस्य च क्रोष्टुः पुत्रो वृजिनस्मांस्ततः स्वाहिस्ततो रुषे कुर्वै तस्य चित्ररथस्ततः शशबिन्दुर्महायोगी महाभोजो महानभूत् चतुर्दश महारत्न चक्रवर्त्य पराजितः तस्य पत्नीसहस्राणि दशानां सुमहायशः दशलक्षसहस्राणि पुत्राणां ताश्वजी जनद तेषां तु षट्प्रधानानां पृथुश्रवस आत्मजः धर्मो नाम सनातस्य हयमेधशतस्य याट् तत्सुतो रुचकस्तस्य पञ्चासन्नात्मजः शृणु पुरुजिदृक्म रूपमे येषु पृथुज्यामघ संहितः ज्यामघस्त्व प्रजोः पेण्यां भार्यां शैव्यापतिर्भयात् नाविन्दच्छत्रुभवनात् भो भोज्यां कन्या महारसेत् भोज्यां कन्या महारसेत् रथस्थां तां निरीक्ष्याः सव्यापतितमरपतिममरसिता केयं कुहकमत्स्थानं रथमारोपितेति वै स्नुषा तवेत्यभिहिते स्मयन्ति पतिम ब्रवीद् अहं वन्ध्या सपत्नी च स्नुषा मेहिषि युजते कथं जनयिष्यसि यं रागी तस्येयमुपयुज्यते
अन्वमोदन्त तद विश्व देवा पितर एव च सव्यागर्भमधात् सव्यागर्भमधात् काले कुमारं सुषुभे शुभं सविदर्भ इति प्रोक्त उपयमे स्नुषां सतिं इति श्रीमद्भागवतं प्राणिपालं संहितायां नमस्कन्दीपेवंशानुगुणे त्रयोविंशोऽध्याय श्री हरये नमः अथ चतुर्विंशोऽध्याय श्री शुक उवाच तस्यां विदर्भो जनयत् पुत्रौ नाम्ना शुकक्रथौ तृतीयं रोमपादं च विदर्भकुलनन्दनं रोमपादसुतो बभ्रुर्बभ्रोः कृति रजायत उशिकस्तात् सुत अस्तस्मात् चेदिष्टैद्यादयो नृपक्रथस्य कुन्तिः पुत्रोऽभूत् धृष्टिस्तस्याथ निर्वृतिः ततो दशार्हो नाम्नाभूत् तस्य व्योमः सुतस्ततः जीमूतो विकृतिस्तस्य यस्य भीमरथः सुतः ततोः नवरथः पुत्रो जातो दशरथस्ततः करम्भिः शकुनेः पुत्रो देवरातस्तदात्मजः देवक्षेत्रस्ततस्तस्य मधुः पूर्वसाधन पुरुहोत्रस्वनो पुत्रस्तस्यायु सात्वतस्ततः भजमानो भजिर्दिव्यो वृष्णिर्देवा वृधोऽन्धक सात्वतस्य सुतः सप्त महाभोजश्च मारिष भजमानस्य निम्लोचिः किङ्किणो धृष्टिरेव च एकस्यामात्मजाः पत्न्या अमन्यस्यां च त्रयः सुता शताजिच सहस्राजि दयुताजिदिति प्रभो बभ्रुर्देवावृध सुत स्तयोः श्लोकौ पठन्ति नु यथ एव शृणुमो दूरात् दूरात् सम्पश्यामस्तथान्तिकात् बभ्रुः श्रेष्ठो मनुष्याणां देवैर्देवावृधसमः पुरुषः पञ्चसहस्रिश्च षट् सहस्राणि चाष्ट च ये मृतत्वमनुप्राप्ता बभ्रुर्देवावृधादपि महाभोजोऽपि धर्मात्मा भोजा आसंस्तदन्वये वृष्णेः सुमित्रः पुत्रोऽभूत् युधाजि च परन्तप सिनिस्तस्यान मित्रश्च निम्नोऽभूदनमित्रतः शत्राजितः प्रसेनश्च निम्नस्याप्यासतुः सुतौ अनमित्रसुतो योऽन्यः सिनिस्तस्याथ सात्यकः युधान सात्विकीर्वै जयस्तस्य कुणिस्ततः युगन्धरो न मित्रस्य वृष्णिः पुत्रो परस्नतः परस्ततः स्वफलकश्चित्ररथश्च स्वफल्कश्चित्ररथश्च गान्धिन्यां च स्वफल्कतः अक्रूरप्रमुखा आसन् पुत्राद्वादशभिसुतः आसङ्गः सारमेयश्च मृदुरो मृदुविद्गिरिः धर्मवृद्धः सुकर्मां च क्षेत्रोपेक्षोरिमर्दनः शत्रुघ्नो गन्धमादश्च प्रतिबाहुश्च द्वादशः तेषां श्वसा शुचिराख्य द्वावक्रूरसुता भवे देवबानुपदेवश्च तथा चित्ररथात्मजः पृथुर्विदुरथा द्याश्च बहवो विष्णुनन्दनः कुकुरो भजमानश्च शुचिः कल्कम्बलबर्हिषः कुकुरस्य सुतो बह्निर्विलोमातनयस्ततः कपोतरोमा तस्यानुः सखायस्य च तुम्बुरोः अन्धको दुन्दुभिस्तस्मात् दरिद्योतः पुनर्वसुः तस्याहुकश्चाहुकी तस्याहुकश्चाहुकी च कन्या चैवाहुकात्मजौ देवकश्चोरसेनश्च चत्वारो देवकात्मजः देववानुपदेवश्च सुदेवो देववर्धनः तेषां स्वसारः सप्तासन् सुधृतदेवादयो नृप शान्तिदेवोपदेवा च श्रीदेवा देवरक्षिता सहदेवा देवकी च वसुदेव उवाहतः कंसः सुनामान्यग्रोध कङ्कः शङ्कुः सुहोस्तथा राष्ट्रपालोऽथ दृष्टिश्च तुष्टिमान उग्रसेनयः कंसः कंसवती कङ्का शूरभूराष्ट्रपालिका उग्रसेन दुहितरो वसुदेवानुजस्त्रियः शूरो विदुरथा दासीद् भजमानः सुतस्ततः श्रीनिस्तस्मात् स्वयं भोजो हृदि कस्तत्सुतो मतः देवबाहुः शतधनुः कृतवर्मेति तत्सुतः देवमीढस्य शूरस्य मारिषा नाम पद्मभोध तस्यां स जनयामास दशपुत्रा नकलमसान् वसुदेवं देवभागं देवश्रम श्रवसमानकं श्रीदेवं श्यामकं कङ्कं समेकं वत्सकं भृगं देवदुन्दुभयो नेदु रानकायस्य जन्मनि वसुदेवं हरेः स्थानं वदन्त्या नकदुन्दुभिं पृथा च श्रुतदेवा च श्रुतकीर्तिः श्रुतश्रवः राजाधिदेवी च एतेषां भगिन्यः पञ्चकन्यकः कुन्तेः सख्युः पिता असुरो ह्यपुत्रस्य पृथा मदात् सापदुर्वासशोभिद्यां देवहूतिं प्रतोषितात् तस्या वीर्यपरीक्षार्थ माजुहाव रविं शुचिं तदैवोपागतं देवं वीक्ष्य विस्मितमानसा प्रत्यासं प्रयुक्ताय मे या हि देव क्षमस्व मे अमोघं दशनं देवी
आधित से त्वयी चात मजम यो निर्यथा न दुष्यत कर्ता हम ते सुमध्य में इति तस्याम स आधाय गर्भम सूर्य दिवम गतः सद्य कुमार समझगे द्वितीय यो भास्कर तम सात्य जन्मदी त्वय कृष्णालोक से बिभेदी प्रविता मोहस्ता वाह पांडुर्वय सत विक्रम सुत देवान्थु कारुषो कारुषो वृद्ध शर्मा समग्रहेद यश्याम भूत बंदंत भक्त ऋषि सप्तो सुतः कैके योधिष्ठ श्रुतकीर्ति मिंदत सतर्दनादयस्तः पंचासन कैकय सुतः राजाधिदेव्या मंत्यो जय सेनो जनिष्ठ दमघोषेदिराज श्रुता श्रव समग्रहित शिशुपाल सुतस्तः कथितस्त संभव देवभागस्य कंसा चित्रकेतु बृहद्बलौ कंसवत्यां देवश्रवसः सुवीर इसुमांस तथा कंकाया मानका जात सत्यजित पुरजित तथा स्त्रिंजयो राष्ट्रपाल्यां च वृषदुर्मर्षणादिकान् हरिकेश हिरण्याक्ष सौ शूर भूम्यां च श्यामक मिश्रकेश्यामप्सरसि वृकादीन् वत्सकस्तथा तक्षपुष्करशालादीन् दुर्वार्ष्यां वृकादधे सुमित्रार्जुनपालादीन् छमिकान् कातु सुदामिनी कङ्कस्य कणिकायां वै रितधाम जयावपि पौरवी रोहिणी भद्रा मदिरारोचना इला देवकी प्रमुख आसन पत्न आनक दुन्दुभे बलम गदम सारणम च दुर्मदम विपुलम ध्रुवम वसुदेवस्तु रोहिण्यम कृतादी नुदपादयत सुभद्रो भद्रवाहश्च दुर्मदो भद्रयेव च पौरव्यास्तनया हेति भूताद्या द्वादशा भवन नन्दोपनन्द कृतक शूराद्या मदिरात्मजः कौशल्या केशनम त्वेक मसुत कुलनन्दनम रोचनाया मतो जाता हस्त हेमाङ्गदा गदादयः इलाया मुर्बलकादीन यदू मुख्या नजी जनत विपृष्टो धृत देवाय मेकानक दुन्दुभे शांति देवात्मजा राजन स्थम प्रतिसुतादय राजान कल्प वर्षाद्या उपदेवा सुतादश वसु हंस सुवंसाद्य श्रीदेवायास्तु सरसुता देवरक्षित या लब्धा नवचात्र गदादय वसुदेव सुता नष्ट बाधधे सदेवया पुरु विश्रुत मुख्यांस्तु साक्षात धर्म वसुनिव वसुदेवस्तु देवक्य मष्टपुत्र नजी जनर कीर्तिमंतम सुशेणम च भद्रसेन मुदारधि ऋजुम संवर्धनम भद्रम शंकर्षण महेश्वरम अष्टमस्तु तयराशि स्वयमेव हरिः किल सुभद्रा च महाभाग तव राजन पितामहे यदा यदेह धर्म से क्षय वृद्धिश्च पाप्मनः तदा तु निश आत्मानं सृजते हरिः न यस्य जन्मनो हेतुः कर्मणो वा महीपते आत्मायां विनेशस्य परस्य द्रष्टुरात्मनः यन्माया चेष्टितं पुंसः स्थित्युत्पत्त्यप्यया यहि अनुग्रहस्त्वन्निवृत्ते रात्मलाभा यचेष्यते अक्षहिणीनां पतिभिः रसुरन्तप्लाञ्छने भुव आक्रमम्यमाणाय आभाराय कृत्वद्यमः कर्माणि परिमेयाणि मनसापि सुरेश्वरे सहसङ्कर्षणसक्रे भगवान् मधुसूदनः कलौ जनिष्यमाणानं दुःखशोक तमोहनुद अनुग्रहाय भक्तानां सुपुण्यं व्यतनोदयशः यस्मिन् सङ्कर्षण सत्कर्ण पीयुषे यशस्तीर्थपरे सकृत् श्रोत्राञ्जलिरूपस्पृश्य धुनुतेः कर्मवासना भोजवृष्ण्यन्धक मधु सुरसेन दशारकैः श्लाघनीये हितः सस्वत् कुरुसृञ्जय पाण्डुभिः स्निग्धस्मितेक्षितो दारिर्वाक्यैर्विक्रमलीलया निर्लोकं रमयामास मूर्त्या सर्वाङ्गरम्या यस्यानन मकरकुण्डलचारुकर्णं भ्रातृकपोलशुभगं सविलासहासं नित्योत्सवं त्रिपुरदिशिभिः पिबन्त्यो नार्यो नरासमुदितः कुपिता निमेश्च जातो गतः पितृगृहात् भजमेधितातो हत्वारि